नमो नमः। गते पाठे अस्माभिः भगवतः श्रीरामस्य केषाञ्चन गुणानां दर्शनं कृतम्। तत्र वाल्मीकिः नारदं प्रति पृष्टवान् यत् कः अस्मिन् लोके गुणवान्, वीर्यवान्, धर्मज्ञः, कृतज्ञः, सत्यवाक्यः तथा च दृढव्रतः अस्ति इति। एतानि सर्वाणि भगवतः श्रीरामस्य विशेषणानि इति अस्माभिः ऊहितमेव स्यात्। इदानीम् अग्रिमयोः श्लोकयोः तस्यैव अनुवर्तनं भविष्यति। अतः अस्मिन् पाठे वयं श्लोकद्वयं युगपत् पश्यामः। चारित्रेण च को युक्तः सर्वभूतेषु को हितः विद्वान् कः कः समर्थश्च कश्चैकप्रियदर्शनः आत्मवान् को जितक्रोधो द्युतिमान् को न सूयकः कस्य बिभ्यति देवाश्च जातरोषस्य संयुगे। पदच्छेदः। चारित्रेण च कः युक्तः सर्वभूतेषु कः हितः विद्वान् कः कः समर्थः च कः च एकप्रियदर्शनः आत्मवान् कः जितक्रोधः द्युतिमान् कः अनसूयकः कस्य बिभ्यति देवाः च जातरोषस्य संयुगे इति पदच्छेदः। इदानीम् अत्र अवधातव्यः अंशः नाम पदच्छेदकरणावसरे समस्तपदानां छेदः न करणीयः। पदच्छेदः नाम सन्धेः विच्छेदः करणीयः। उदाहरणार्थं कश्चैकप्रियदर्शनः इत्यत्र एकप्रियदर्शनः इति समस्तं पदमस्ति। अतः तत्र एक प्रिय दर्शनः इति विच्छेदः न करणीयः। अपि तु सन्धिः यत्र दृश्यते तत्र पदच्छेदः करणीयः, नाम कः च एकप्रियदर्शनः इत्येवं रूपेण। अत्र कश्चन विशेषः उच्यते। सन्धिः इति शब्दः अधुना अस्माभिः श्रुतः। सन्धिः इति शब्दः पुल्लिङ्गे वर्तते। अस्माकं प्रायः अन्यथा चिन्तनं स्यात् यत् यथा मतिः, गतिः, कृतिः इत्यादयः शब्दाः वर्तन्ते ते स्त्रीलिङ्गे, तद्वदेव सन्धिः इति शब्दः अपि स्त्रीलिङ्गे स्यात्। किन्तु सन्धिः, निधिः, परिधिः इत्येते शब्दाः पुंसि वर्तन्ते। सः सन्धिः इति वक्तव्यम्। यतोहि नीतिः, गतिः, मतिः, कृतिः इत्यत्र स्त्रियां क्तिन् इति सूत्रेण क्तिन् इति प्रत्ययः अस्ति। सः अन्यः प्रत्ययः। किञ्च सन्धिः, निधिः, परिधिः इत्यत्र उपसर्गे घोः किः इति सूत्रेण किः इति प्रत्ययः अस्ति। सः च अन्यः प्रत्ययः इति कश्चन विशेषः। इदानीं प्रकृतम् अनुसरामः। अस्माभिः श्लोकयोः अन्वयः करणीयः अस्ति। पूर्वस्मिन् श्लोके अस्ति इति क्रियायाः अध्याहारः अस्माभिः कृतः आसीत्। सः एव अत्रापि आवश्यकः। कः चारित्रेण युक्तः अस्ति, कः सर्वभूतेषु हितः अस्ति, कः विद्वान् अस्ति, कः समर्थश्च अस्ति, कः च एकप्रियदर्शनः अस्ति इति तृतीयस्य श्लोकस्य अन्वयः। कः आत्मवान् अस्ति, कः जितक्रोधः अस्ति, कः द्युतिमान् अस्ति, कः अनसूयकः अस्ति इति चतुर्थे श्लोके प्रथमपङ्क्तेः आशयः अन्वयः, क्षम्यताम्। अन्तिमायाः पङ्क्तेः अन्वय तथा च आशयविषये किञ्चित् अनन्तरं चिन्तयामः। इदानीम् अन्वयः अस्माभिः दृष्टः। तत्र वाल्मीकिः नारदं पृच्छति यत् अस्मिन् लोके नाम
पूर्वतनश्लोकतः साम्प्रतम् अस्मिन् लोके इत्यस्य अन्वयः अत्रापि अस्ति। अतः साम्प्रतम् अस्मिन् लोके कः चारित्रेण युक्तः अस्ति, कः सर्वभूतेषु हितः अस्ति, नाम शीलसम्पन्नः पुरुषः अस्मिन् लोके कः अस्ति, किञ्च सर्वेषु प्राणिषु हितकरः अस्मिन् लोके कः अस्ति इति प्रश्नः तेन कृतः। अपि च कः पुरुषः अस्मिन् लोके विद्वान् वर्तते। विद्वान् नाम शास्त्रज्ञः, शास्त्रोका ज्ञाता इत्युक्ते निखिलशास्त्रनिष्णातः इति एतादृशः पुरुषः कः। अपि च सर्वकार्यसम्पादनपटुः समर्थः इत्यनेन किम् उच्यते इति चेत् सर्वेषु कार्येषु निष्णातः इति। क्षमः, सर्वाणि कार्याणि कर्तुं क्षमः, समर्थः, पटुः इति एतादृशः पुरुषः कः अस्ति। अपि च एकप्रियदर्शनः नाम सर्वेषां सर्वदा प्रियः पुरुषः कः इति। एकं प्रियं दर्शनं यस्य, एकं केवलं प्रियं दर्शनं यस्य, नाम सर्वदा सर्वेषां लोकानां प्रियः कः भवति इत्यर्थः। यथा कृष्णः सर्वेषां नित्यं प्रियः आसीत्, एवमेव श्रीरामः अपि सर्वेषां प्रियः आसीत्। तस्मात् वाल्मीकिः पृष्टवान् यत् सर्वेषामपि एतादृशानां गुणानां भाण्डागारः इति पुरुषः कः अस्ति। सर्वेषामपि गुणानां स्थितिः एकस्मिन्नेव पुरुषे वर्तते वा, यदि वर्तते तर्हि तादृशः पुरुषः कः इति प्रश्नः तस्य आसीत्। अग्रिमे श्लोके अपि आत्मवान् कः, कः जितक्रोधः, कः द्युतिमान्, कः अनसूयकः इति पृष्टम्। भगवतः श्रीरामस्य बहूनां गुणानां दर्शनम् अत्र जायमानमस्ति। आत्मवान् नाम आत्मा अस्य अस्ति इति तादृशः भवति आत्मवान्। आत्मा तु सर्वस्य भवति, अस्माकमपि भवति, किन्तु आत्मा अस्य अस्ति इत्यनेन किं विवक्षितम् इति चेत् आत्मा येन स्वाधीनीकृतः नाम स्वाधीनान्तःकरणः इति तादृशः कः अस्ति। वस्तुतः किं वक्तुम् इष्यते अत्र, आत्मवान् नाम कः जितेन्द्रियः अस्ति इति। इन्द्रियाणि कस्य स्वाधीनीकृतानि वर्तन्ते इति पृष्टम्। किञ्च जितक्रोधः नाम जितः क्रोधः येन, नाम केन स्वस्य क्रोधः वशीकृतः वर्तते, क्रोधरहितः पुरुषः कः अस्ति। वस्तुतः अस्माकं जीवने क्रोधस्य वशीकरणमेव महत् कष्टं भवति। वयं चिन्तयामः यत् वयं क्रोधस्य वशीकरणं बहु सुलभतया कर्तुं शक्नुमः इति, परन्तु यस्य समीपे वस्तुतः अहङ्कारः ईगो इति न भवति सः एव जितक्रोधः भवितुं शक्नोति। भगवद्गीतायामपि क्रोधस्य दोषाणां विषये नाम क्रोधेन किं किं सम्पद्यते इति विषये दत्तमस्ति, भवन्तः जानीयुः। क्रोधात् भवति सम्मोहः, सम्मोहात् स्मृतिविभ्रमः, स्मृतिभ्रंशात् बुद्धिनाशो, बुद्धिनाशात् प्रणश्यति इत्येवं रूपेण। तस्मात् शक्तिमतः पुरुषस्य क्रोधः स्वाभाविकः, परन्तु शक्तिमान् पुरुषः यदि जितक्रोधः भवति तर्हि सः अत्यन्तं शोभते। अतः जितक्रोधः, वशीकृतक्रोधः इत्येतादृशः पुरुषः लोके कः अस्ति इति वाल्मीकिना नारदं प्रति पृष्टम्। अपि च द्युतिमान् इति, द्युतिः नाम किम् इति चेत् तेजः अथवा कान्तिः। कान्तिसम्पन्नः तेजस्वी पुरुषः कः अस्ति इति। अपि च अनसूयकः। असूया नाम किम् इति चेत् असूया नाम गुणेष्वपि दोषारोपः असूया इति उच्यते। अन्यस्य विषये असूया भवति नाम यदि कस्यपि दोषः नास्ति तथापि वयं यदि तस्य विषये अन्यथा भावं स्थापयामः तर्हि अस्माकं तस्य विषये असूया अस्ति इत्यर्थः। तर्हि अस्मिन् लोके असूयारहितः, असूयाशून्यः पुरुषः कः अस्ति इति प्रश्नः महर्षिणा नारदं प्रति कृतः।
एवञ्च अस्मिन् लोके चारित्रेण युक्तः पुरुषः कः अस्ति, चारित्रसम्पन्नः पुरुषः कः अस्ति, सर्वभूतानां प्रियः हितकरः कः अस्ति, विद्वान् समर्थः सर्वेषां प्रियः, तथा च वशीकृतक्रोधः, स्वाधीनान्तःकरणः नाम जितेन्द्रियः, तथा च द्युतिसम्पन्नः नाम तेजस्वी, अपि च अनसूयकः असूयारहितः पुरुषः कः वर्तते इति प्रश्नः तेन कृतः। इदानीम् अन्तिमं वाक्यं प्रति आगच्छामः। कस्य बिभ्यति देवाश्च जातरोषस्य संयुगे इति अस्ति। अस्माभिः प्रायः ज्ञातं स्यात् यत् भी इति धातोः प्रयोगे पञ्चम्याः उपयोगः भवति। नाम भी धातोः लट् लकारे प्रथमपुरुषे एकवचनं रूपं किं, बिभेति इति। चोरात् बिभेति, चोरात् भयं प्राप्नोति इत्यर्थे वयं किं वदामः, चोरात् बिभेति, चोरात् इति पञ्चमी। अतः भीत्रार्थानां भयहेतुः इति सूत्रेण भीत्रार्थानां धातूनां प्रयोगे भयस्य हेतुः यः वर्तते तस्य पञ्चमी विभक्तिः उक्ता वर्तते। अतः चोरात् भयम् अथवा वृकात् भयं, सिंहात् भयं, राक्षसात् बिभेति इत्येवं प्रयोगाः भवन्ति। मातुः बिभेति, पितुः बिभेति इति। तर्हि अत्र कस्य बिभ्यति इति प्रयोगः महर्षिणा कथं कृतः इति एतदस्माभिः द्रष्टव्यमस्ति। सर्वप्रथमं बिभ्यति इति किं रूपम् इति द्रष्टव्यम्। बिभ्यति इति भी भये इति धातोः लट्लकारस्य प्रथमपुरुषस्य बहुवचनस्य रूपम् इति स्मरणीयम्। वस्तुतः बिभ्यति इति किं भासते, यत् एकवचनस्य रूपमस्ति इति भासते, परन्तु एतत् बहुवचनस्य रूपम्। अतः पश्यन्तु, देवाः बिभ्यति इति उक्तं। देवाः इति बहुवचनमस्ति। देवः बिभेति, देवाः बिभ्यति। कथं चलति एषः धातुः, बिभेति, बिभितः, बिभीतः। द्विवचने रूपद्वयमस्ति, बिभितः, बिभीतः। बहुवचने बिभ्यति इति रूपम्। देवाः बिभ्यति, राक्षसाः बिभ्यति, बालकाः बिभ्यति। एवम्। इदानीं कस्य बिभ्यति इति प्रयोगः कथं जातः इति अस्माकं प्रश्नः आसीत्। तर्हि अत्र अन्वयः किञ्चित् भिन्नः अस्ति इति ज्ञातव्यम्। कस्य इत्यस्य अन्वयः संयुगे इत्यत्र अस्ति। कस्य संयुगे देवाः बिभ्यति। कस्य इति षष्ठ्यन्तं, जातरोषस्य इत्यपि षष्ठ्यन्तम्। अतः कस्य जातरोषस्य संयुगे देवाः च बिभ्यति। संयुगे नाम समरे अथवा युद्धे। जातरोषस्य नाम किम्, जातः रोषः यस्य इति बहुव्रीहिः। जातरोषस्य नाम तस्य जातरोषस्य नाम यस्य क्रोधः जातः, यस्य रोषः जातः, सः जातरोषः, तस्य जातरोषस्य संयुगे देवाः बिभ्यति इति अन्वयः। नाम कस्य जातरोषस्य पुरुषस्य युद्धे देवाः भयं प्राप्नुवन्ति इति प्रश्नः तेन कृतः आसीत्। नाम कः एवं पुरुषः अस्ति यस्य समरे, यस्य युद्धे देवाः अपि भयं प्राप्नुवन्ति इति प्रश्नः अस्ति। एवञ्च एतावता अस्माकम् अन्वयः सम्पन्नः। अर्थः अपि अस्माभिः अवगतः। यत् वाल्मीकिना नारदं प्रति एतादृश सर्वविशेषणयुक्तः पुरुषः कः अस्ति इति पृष्टमस्ति। किञ्च देवाः अपि कस्मात् भयं प्राप्नुवन्ति इति तस्य प्रश्नः आसीत्। कस्य सङ्ग्रामभूमौ देवाः अपि भयं प्राप्नुवन्ति इति अर्थः अस्माभिः ज्ञातः। इदानीं व्याकरणविशेषाः अस्माभिः द्रष्टव्याः सन्ति।
सर्वभूतेषु इत्यत्र कर्मधारयसमासः। सर्वाणि च तानि भूतानि सर्वभूतानि तेषु सर्वभूतेषु एकप्रियदर्शनः इति दृष्टम्। एकं केवलं प्रियं दर्शनं यस्य सः एकप्रियदर्शनः। एकं नाम केवलम्। जितक्रोधः इत्यत्रापि बहुव्रीहिः। जितः क्रोधः येन सह जितक्रोधः। जातरोषः अपि दृष्टम्। जातः रोषः यस्य सह जातरोषः तस्य जातरोषस्य। अनसूयकः इत्यत्र न असूयकः अनसूयकः इति नैतत्पुरुषसमासः। यथा न दर्शनम् अदर्शनं, न अश्वः अनश्वः, तद्वत् न असूयकः अनसूयकः इति नैतत्पुरुषसमासः। अनन्तरं कृदन्तरूपाणि पश्यामः चेत् हितः इति अस्ति। तत्र धा धातोः क्त प्रत्ययः कृतः अस्ति। यथा सर्वत्रापि पठितः, लिखितः, गतः इत्यत्र सर्वत्रापि यः क्त प्रत्ययः तादृशः एव क्त इति प्रत्ययः अत्र। तत्र क्त मध्ये ककारः गच्छति, तकारः अवशिष्यते। धा क्त इति अस्ति। तत्र धा इत्यस्य स्थाने दधातेर्हिः इति सूत्रेण हि इति आदेशः भवति। अतः किम् अवशिष्टम्? हि त, हितः, हितः, हितौ, हिताः इति रूपाणि चलन्ति। अनन्तरं विद्वान् इत्यत्र विद् इति धातोः वसु इति प्रत्ययः। विद्वस् इति प्रातिपदिकं जातं, तस्य विद्वान् इति प्रथमरूपं भवति, प्रथमान्तं रूपम्। अनन्तरं तद्धितरूपेषु यथा गुणवान् वीर्यवान् इति आसीत् पूर्वतनश्लोके, तद्वदेव प्रायः भवद्भिः ज्ञातमेव स्यात्। आत्मवान् द्युतिमान् इति अस्ति। आत्मवान् इत्यत्र आत्मा अस्य अस्ति इति आत्मवान्, अत्रापि मतु प्रत्ययः। द्युतिमान् इत्यत्र द्युतिः अस्य अस्ति इति द्युतिमान्, अत्रापि मतु प्रत्ययः। अत्र यदि भवन्तः अवलोकितवन्तः स्युः तर्हि कश्चन विशेषः अस्ति। द्युतिमान् इत्यत्रापि मतु प्रत्ययः, आत्मवान् गुणवान् इत्यत्रापि मतु प्रत्ययः, परन्तु द्युतिमान् इति भवति, किन्तु गुणवान् इति भवति। मकारः वकारः इति भेदः अस्ति। द्युतिमान् गुणवान्। अत्र कथं ज्ञातव्यं कुत्र मान् इति भवति कुत्र वान् इति भवति इति चेत् सामान्यतः एवं ज्ञातुं शक्नुमः। यदि शब्दे अकारः श्रूयते अन्ते, उदाहरणार्थं गुण, ज्ञान, वीर्य, अत्र अकारः श्रूयते, तत्र वान् इति करणीयम्। अतः गुणवान्, ज्ञानवान्, वीर्यवान् इति रूपाणि भवन्ति। परन्तु यदि इकारः अथवा अन्यः कश्चित् वर्णः श्रूयेत तर्हि तत्र मान् इति करणीयम्। अतः एव द्युति इत्यत्र इकारः अस्ति अन्ते, अतः द्युतिमान् इति अभवत्। द्युतिमान्, भूमिमान्, कीर्तिमान्, मतिमान्, शक्तिमान् इत्येवं रूपेण। अतः एव शक्तिमान् इति रूपं सम्यक्, परन्तु आर्यमान् इति अपि एकं सीरियल् आगच्छति स्म। तत्र आर्यमान् इति वस्तुतः व्याकरणदृष्ट्या सम्यक् नास्ति, आर्यवान् इति वक्तव्यम्। एवञ्च अनयोः श्लोकयोः विद्यमानाः व्याकरणंशाः अपि अस्माभिः दृष्टाः। पुनरेकवारं श्लोकद्वयम् उक्त्वा अमुं पाठं समापयामः। चारित्रेण च को युक्तः सर्वभूतेषु को हितः, विद्वान् कः कः समर्थश्च कश्चैकप्रियदर्शनः, आत्मवान् को जितक्रोधो द्युतिमान् को न सूयकः, कस्य बिभ्यति देवाश्च जातरोषस्य संयुगे। नमो नमः।